इतिर्भवतु मे स्वर्गे कुविवानरकेऽपि वा सर्वत्र ते स्मृतिम् दत्त्वा पाहि माम् रघुनन्दनादयावृष्टे भवध्वान्तदिवाकरा भवपाशलवित्रस्त्वम् पाहि माम् रघुनन्दना कर्मा कर्म परिज्ञाने धर्माधर्मविवेचने ज्ञानशून्यम् हि सर्वज्ञा पाहि माम् रघुनन्दना भक्तिभावेन सन्दत्ता पत्रपुष्पफलानि वै निवेदितानि स्वीकृत्य पाहि माना सर्वेषाम् कर्मणाम् कार्ता भोक्ता चासीत् भोः कर्मबन्धेभ्यः पाहि माम्स्मृतिपुराणैश्च सर्पशास्त्रागमादिभिः वेद्यम् त्वाम् शरणम् यामि पाहि माम् रघुनन्दना त्वया दत्तम् तुभ्यमेव समर्पये मनोगेः सदा स्थित्वा पाहि माम् रघुनन्दना त्वद्वासभूतहृदये अरिषड्वर्ग आस्थितः बलान्निष्कास्य त्वम् स्थित्वा पाहि माम् रघुनन्दना वृदालापवृदा कार्यैः जन्म मे व्यर्थताम् गतम् पश्चात्तप्तमिदानीम् त्वम् पाहि मां रघुनन्दना सर्वेषु समभावन् त्वाम् निवृत्तगुणवृत्तिनम् आत्मा रामम् प्रपद्येऽहम् पाहि मां रघुनन्दना भवद्दर्शनसौभाग्या मपुनर्भवकारकम् कदा दास्यसि मे राम पाहि मां रघुनन्दना संसारचिक्रकदना त्रस्तम् बद्धम् स्वकर्मभिः रक्षसि त्वम् कादादेव पाहि मां रघुनम् न जाने तरुणोपायम् तव मायाम् दुरत्ययाम् मायातीतम् प्रपद्ये त्वाम् पाहि माम् रघुनन्दना क्षेत्रेऽस्मिर्नामनामाख्ये सीताया लक्ष्मणेन च मारुत्या च वसन्देवा पाहि माम् रघुनन्दना जगदेकधनुर्धारि जगदानन्दकारक जगदेकपुरावासा पाहि माम् रघुनन्दना शतकम् रघुनाथस्या वेङ्कट्रामेण भाषितम् श्रोतारम् पठितारं च पाहि माम् इदं इदम् रघुनन्दनशतकम् आदरासुपल्ली वेङ्कट्रामेण कृतं सम्पूर्णम् दर्वम् श्रीरामार्पणमस्तु